सर्वेष्टप्रदं गजानन स्तोत्रं श्री गणेशाय नमः कपिल नमस्ते विघ्नराजाय भक्तानां विघ्नहारिणे अभक्तानां विशेषेण विघ्नकर्त्रे नमो नमः आकाशाय च भूतानां मनसे चामरेषु ते बुद्धिरिन्द्रैवर्गेषु त्रिविदाय नमो नमः देहानां बिन्दुरूपाय मोहरूपाय देहिनां तयोरभेदभावेषु बोधाय ते नमो नमः साङ्ख्याय वै विदेहानां संयोगानां निजात्मने चतुर्णां पञ्चमायैव सर्वत्र ते नमो नमः नामरूपात्मकानां वै शक्तिरूपाय ते नमः आत्मानां रवयेतुभ्यं हैरम्बायै नमो नमः आनन्दानां महाविष्णुरूपाय नेतिधारिणां शङ्कराय च सर्वेषां संयोगे गणपायते कर्माणां कर्मयोगाय ज्ञानयोगाय जानतां समेषु समरूपाय लम्बोदर नमोऽस्तुते साद्वीनानां गणाध्यक्षा सहजाय नमो नमः तेषां भेदभावेषु स्वानन्दाय च ते नमः निर्मायकस्वरूपाणां योगाय नमो नमः योगानां योगरूपाय गणेशाय नमो नमः शान्तियोगप्रदात्रे ते शान्तियोगमयाय च किं स्तौमि तत द्रे देवेश अतस्त्वां प्रणमाम्यहं ततस्त्वं गणनाथो वै जगादभक्तमुत्तमं हर्षे नमः तायुक्तो हर्षन्मुनि सत्तमा श्रीगणेश उवाच त्वया कृतं मदीयं यत् स्तोत्रं योगप्रदं भवेत् धर्मार्थकाममोक्षाणां दायकं प्रभविष्यति वरं वरयामतस्त्वं दास्यामि भक्तियन्त्रितः भवे त त्वत्समो न भवेत् तात तत्त्वज्ञानप्रकाशकः तस्य तद्वचनं शुत्वा कपिलस्तं मुदाय वहच प्रदीय आमाचलं भक्तिं देहि विघ्नेशमे पराम त्वदीय भूषणं दैत्योवृत्वा सद्यो जगमच ततश्चिंतामणिं नाता त्वं चित्वा यदा यदाहं त्वं स्वरिष्यामि तदात्मानं प्रदर्शय एतदेववरं पूर्णं देहि नाता नमोस्तुते कृच्छ मदववाच तस्य तद्वचनं श्रुत्वा हर्षयुक्तो तदा गजानन उवाचं महाभक्तं प्रेमयुक्तं विशेषतः त्वया यत् प्रार्थितं विष्णो तत्सर्वं प्रभविष्यति तत्पुत्रो भविष्यामि गण गणासुरवदाय च इति श्रीगजाननस्तोत्रं सम्माप्तं यदक्षरपदभ्रष्टं मात्रा हीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव गणाधिपतये नमः ಸದ್ಗುರು ಚರಣಾರವಿಂದಾರ್ಪಣ ಮಸ್ತು ಈ ಶ್ಲೋಕ ನಿಮಗೆ ಇಷ್ಟಾರ್ಥ ಪಕ್ಷದಲ್ಲಿ ಖಂಡಿತ ಒಂದು ಲೈಕ್ ಮಾಡಿ ಒಂದು ಈ ಸ ಚಾನಲ್ನ ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿಕೊಡಿ ಸಂಕಷ್ಟ ನಾಶನ ಗಣಪತಿ ಸ್ತೋತ್ರ ಹಿಂದೆ ಹಾಕಿದ್ವಿ ಹಾಗೆ ಇದು ಸರ್ವೇಷ್ಟಪ್ರದ ಗಜಾನನ ಸ್ತೋತ್ರ ಅಂತ ಕಪಿಲ ಮಹರ್ಷಿಗಳು ಹೇಳಿರುವಂಥದ್ದು ಹಾಗೆಯೇ ಈ ಸ್ತೋತ್ರದಲ್ಲಿ ಗಣೇಶನ ಒಂದು ಇದು ಇದೆ ಭಕ್ತರಿಗೆ ನಾನು ಎಲ್ಲ ಇಷ್ಟಾರ್ಥಗಳನ್ನು ನೆರವೇರಿಸ್ಕೊಡ್ತೀನಿ ಅಂತ ಒಂದು ಅಭಯ ಕೂಡ ಇಲ್ಲಿ ಹೇಳಲ್ಪಟ್ಟಿದೆ धन्यवाद